श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे अष्टषष्टितमः सर्गः। कुम्भकर्णं हतं दृष्ट्वा राघवेण महात्मना राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन्। राजन् सकालसङ्काशः संयुक्तः कालकर्मणा विद्राव्य वानरीं सेनां भक्षयित्वा च वानरान् प्रतपित्वा मुहूर्तं च प्रशान्तो रामतेजसा कायेनार्थप्रविष्टेन समुद्रं भीमदर्शनं निकृत्तकण्ठोरुभुजः विक्षरन् रुधिरं बहु रुद्ध्वा द्वारं शरीरेण लङ्कायाः पर्वतोपमः। कुम्भकर्णस्तव भ्राता काकुत्स्थशरपीडितः लगण्डभूतो विकृतः दावदग्ध इव द्रुमः। तं श्रुत्वा निहतं संख्ये कुम्भकर्णं महाबलं रावणः शोकसन्तप्तः मुमोह च पपात च। पितृव्यं निहतं दृष्ट्वा देवान्तकनरान्तकौ त्रिशिराश्चातिकायश्च रुरुदुः शोकपीडिताः। भ्रातरं निहतं दृष्ट्वा रामेणाक्लिष्टकर्मणा महोदरमहापार्श्वौ शोकाक्रान्तौ बभूवतुः। ततः कृच्छ्रात् समासाद्य संज्ञां राक्षसपुङ्गवः कुम्भकर्णवधाद्दीनः विललापस रावणः। हा वीर रिपुदर्पघ्न कुम्भकर्ण महाबला त्वं मां विहाय वै दैवात् यातोऽसि यमसादनम्। मम शल्यम् अनुधृत्य बान्धवानां महाबल शत्रुसैन्यं प्रताप्यैकः त्वं मां सन्त्यज्य गच्छसि। इदानीं खल्वहं नास्मि यस्य मे दक्षिणो भुजः पतितोऽयं समाश्रित्य न बिभेमि सुरासुरात्। कथमेवं विधो वीरः देवदानवदर्पः कालाग्निरुद्रप्रतिमः रणे रामेण वै हतः। यस्य ते वज्रनिष्पेषः न कुर्याद्व्यसनं सदा स कथं रामबाणार्तः प्रसुप्तोऽसि महीतले। एते देवगणाः सार्धं ऋषिभिर्गगने स्थिताः निहतं त्वां रणे दृष्ट्वा निनदन्ति प्रहर्षिताः। ध्रुवम् अद्यैव संहृष्टाः लब्धलक्षाः प्लवङ्गमाः आरोक्ष्यन्ति हि दुर्गाणि लङ्काद्वाराणि सर्वशः। राज्येन नास्ति मे कार्यं किं करिष्यामि सीतया कुम्भकर्णविहीनस्य जीविते नास्ति मे रतिः।
यद्यहं भ्रातृहन्तारं न हन्मि युधि राघवम् ननु मे मरणं श्रेयः न चेदं व्यर्थजीवितम् अद्यैव तं गमिष्यामि देशं यत्रानुजो मम न हि भ्रातॄन् समुत्सृज्य क्षणं जीवितुमुत्सहे देवा हि मां हसिष्यन्ति दृष्ट्वा पूर्वापकारिणम् कथम् इन्द्रं जयिष्यामि कुम्भकर्ण हते त्वयि तदिदं माम् अनुप्राप्तं विभीषणवचः शुभम् यदज्ञानान्मया तस्य न गृहीतं महात्मनः विभीषणवचो यावत् कुम्भकर्णप्रहस्तयोः विनाशोऽयं समुत्पन्नः मां व्रीडयति दारुणः तस्यायं कर्मणः प्राप्तः विपाको मम शोकदः यन्मया धार्मिकः श्रीमान् स निरस्तो विभीषणः इति बहुविधमाकुलान्तरात्मा कृपणमतीव विलप्य कुम्भकर्णम् न्यपतदथ दशाननो भृशार्तः तमनुजमिन्द्ररिपुं हतं विदित्वा इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 68तमः सर्गः।